ज्योतिस्वरूपे श्री पूर्ण विष्कलांबा समेत हरिहर पुत्रय्यप्प स्वामी देवताभ्यो नमो नमः। ज्योतिस्वरूपे श्री पूर्ण विष्कलांबा समेत हरिहर पुत्रय्यप्प स्वामी देवताभ्यो नमो नमः। ध्यायामि ध्यानं समर्पयामि आवाहनार्थे आसनं समर्पयामि पादयोः वाद्यं समर्पयामि पूतोनि हस्तयोः हरिकं समर्पयामि मुखे आचमन्यं समर्पयामि स्नानं समर्पयामि पयादि पञ्चामृतस्नानं स्नापयामि पंचामृतस्नानानन्तरं शुद्धोदकस्नानं स्नापयामि शुद्धोदकस्नानानन्तरं రెండు పూలు పెట్టండి प्रतिष्ठापनार्थे पुष्पानि समर्पयामि ఈ వస్త్రం ముట్టుకోండి వస్త్రోపవస్త్రార్థే కారపాసవస్త్రం సమర్పయామి ఒక గంధం చుక్క పెట్టండి విలేపనార్థే చందనం సమర్పయామి శ్రీఖండం చందనం దివ్యం పసుపు కుంకుమ श्रीखंडं चंदनं दिव्यं गंधाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चंदनं प्रतिगृह्यतां चंदनं समर्पयामि हरिद्रादि कुंकुम विलेपनं समर्पयामि पूल पेट्टंడి पुष्पैः पूजयामि धूमाग्रहापयामि दीपं दर्शयामि नैवेद्यं निवेदयामि पंडपन नीरु चल्लंడి नैवेद्यं निवेदयामि ओम प्राणाय स्वाहा अगरबत्ती धूमाग्रहापयामि दीपं दर्शयामि नैवेद्यं निवेदयामि ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि मूड साफ नीरु हस्तवृक्षान्नं समर्पयामि मुखवृक्षान्नं समर्पयामि पादवृक्षान्नं समर्पयामि करोतवर्तनार्थे चन्दनं समर्पयामि రెండు పూలు పెట్టండి పూగి ఫలతాంబూల సువర్ణముద్ర దక్షిణార్థే పుష్పాన్ని సమర్పయామి मंगलमहनीराजन दीपं दर्शयामि असिलगिरि समं शात्कज्जलं सिन्धुपात्रे सुरधरवरशाखा लेखनी वक्त्रमूर्वे लिव्येदि गृहीत्वा शारदा सार्वकालं सुरविदवगुणानामीशपालं नयाति मंगलमहनीराजन दीपं दर्शयामि मंगलमहनीराजन दीपानन्तरं शुद्धाचमन्यं समर्पयामि मन्त्रपुष्पाञ्जलिं भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्त्रः प्रचोदयात् इति मन्त्रपुष्पाञ्जलिं समर्पयामि రెండు పూలు పెట్టండి ఇది మంత్రపుష్పాంజలిం సమర్పయామి నమస్కరోమి మళ్ళీ అట్లాగే రెండు పూలు పట్టుకొని చేయండి స్వామి ధ్యానం చేయండి శ్రీ సుస్మితేందువదనం శబరాద్రివాసం చిన్ముద్రభూషితకరం వ్రతయోగపట్టం वामाब्जहस्तपरिदर्शितपादपद्मं नवमि प्रभुं हरिहरात्मजमद्भुतेशं तेजोमण्डलमध्यगं त्रिनयनं दिव्याम्बरालङ्कृतं देवं पुष्पशरेक्षुकार्मुकलसन् माणिक्यपात्राभयं बिभ्राणं करपङ्कजे पदगजस्कन्धाधिरूढं विभुं शास्तारं शरणं भजामि सततं त्रैलोक्यसम्मोहनं भूतनाथ सदानन्द सर्वभूतदयाकरा रक्ष रक्ष महाबाहो शास्ते तुभ्यं नमो नमः ध्यायामि ध्यानं समर्पयामि आवाहनार्थे आसनं समर्पयामि पादयोः वाद्यं समर्पयामि हस्तयोः वरिं समर्पयामि मुखे आचमन्यं समर्पयामि मुखे आचमन्यं समर्पयामि स्नानं समर्पयामि ఆన్లైన్ లింక్ పెడతా స్వామి వినేస్తాను వాడలేదు स्नानं समर्पयामि यत्पुरुषेण हविषा देवायज्ञवतन्वता वसन्तोऽस्यासीदाज्यं ग्रीष्मैर्वशरद्भिः स्नानं समर्पयामि पयादिपञ्चामृतस्नानं स्नापयामि नैयाभिषेकम् टिकट नंबर इस्ते Sebenarnya
ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवपदोदनिषभे नमः नमस्ते स्तुधन्वने बाहुभ्यां हृदे नमः या दनिषु शिवतमा शिवं बभूवते धनुः शिवाशरव्याया नो रुद्रप्रणया या ते रुद्रशिवा धनुरघोरा वामराजिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः या विशुङ्गिरिशन्दहस्ते विभरकस्तवे शिवाङ्गीरित्रतां कुरु माहिंसे पुरुषं जगत शिवेन वजनात्मा गिरिशाच्छामदामति यथानस्तवमिज्जगत क्ष्मकुं सुमनासद अध्यवोचतदिभक्ताः प्रथमो दैत्यो भिषक अहिमोष्टसर्वनाञ्जम्भयस्तर्वाश्रयात् असौ यस्ताम्रो आरुणवत बभ्रस्तु मङ्गलः एचेमागुं रुद्राभितो दिक्षु श्रिताः सहस्रशो वै शाकुं हेड ईमहे संयोवदर्पदिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधोये अस्य सत्त्वानो मण्डेभ्यो करन्नमः कमुञ्जतन्वनस्तोर्जां याश्च ते हस्ते शवः पराता भगवोप अवदत्य धनुस्त्वगुंसहस्राक्षिषुते शुधे निशीरिशल्यानां मुखाशिकोदनसमना भव नित्यं धनकपर्धिनो शल्यो पाणवाकुमत अनेशन्नस्येजव आपरस्य निशङ्कतिः याते हेतिर्मेढुष्टमहस्ते याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्ममेक्ष्मया परिभुजा नमस्ते स्तवायुधायानाददाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिदे धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यगीषुतिस्तवारे अस्मन्निधेहितं शम्भवे नमः नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाख्यरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनानीशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः त्रिशूलाम्पतये नमो नमः पिञ्जराय द्विषीमदेवधीनाम्पतये नमो नमो बभ्लुषाय विव्याधिनेन्नानाम्पतये नमो नमो हरिकेशायोपवीदिने पुष्टानाम्पतये नमो नमो भवस्य हेत्यै जगसाम्पतये नमो नमो रुद्रायागताविने क्षेत्राणाम्पतये नमो नमः सूताय हन्त्याय पदानाम्पतये नमो नमो रोहिताय स्तपतये वृक्षाणाम्पतये नमो नमो मन्त्रणे वानिजाय कक्षाणाम्पतये नमो नमो भुवन्द एवारिवस्कृताय औषधीनाम्पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनाम्पतये नमो नमः कृत्स्नपीठाय धावते तत्त्वनाम्पतये नमः नमः सहमानाय व्याधिनीनाम्पतये नमो नमः ककुभाय निषङ्गिने स्तेनानाम्पतये नमो नमो निषङ्गिन शुधिमते दुष्कराणाम्पतये नमो नमो पञ्चते परिपञ्चते स्थायुनां उष्णीशिने गिरिजराय गुलुञ्चानाम्पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्चवो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्चवो नमो नमः आयच्छभ्यो विभ्रजद्भ्यश्चवो नमो नमो स्यभ्यो विद्यद्भ्यश्चवो नमो नमः आसीनेभ्यश्चयानेभ्यश्चवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्चवो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्चवो नमो नमः सभाभ्यस्तभापतिभ्यश्चवो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्चवो नमः नमः व्याधिनीभ्यो विद्यन्तीभ्यश्चवो नमो नमः उगनाभ्यस्त्रिमुहतीभ्यश्चवो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्चवो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्चवो नमो नमो गणेभ्यो गणपतिभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्चवो नमो नमो रथिभ्यो रथेभ्यश्चवो नमो नमो रथेभ्यो रथपतिभ्यश्चवो नमो नमः सेनाभ्यस्तेनानिभ्यश्चवो नमो नमो नमः स्तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमः निष्टेभ्यो निषादेभ्यश्चवो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्चवो नमो नमो मृगयुभ्यश्वनिभ्यश्चवो नमो नमः अश्वभ्यश्वपतिभ्यश्चवो नमः नमो भवाय च रुद्राय नमः शर्वाय च पशुपतये च नमो
नीलग्रीवाय च शितिकण्ठाय च नमः कपर्धिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो मेढुष्टमाय च सुमते च नमो ह्रस्वाय च ह्रस्वाय च वामनाय च नमो बृहते च परिशीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय च नमः स्वन्याय च नमः श्रोत्याय च द्वीप्याय च नमो ज्येष्ठाय कनिष्ठाय च नमः पूर्वजाय च वरजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसूर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च शुरथाय च नमः शूराय च वभिन्दते च नमो वर्विने च वरूधिने च नमो बिल्विने च कवचिदे च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रकृशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमः तीक्ष्णे च वेजायुधिने च नमः सुवायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्ट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे बधाय च दूरे बधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेशे हरियो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्धिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवे हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्धिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः परिण्याय च पर्णसत्याय च नमो पगुरमानाय च भिघ्नते च नमः खिदते च प्रखिदते च नमो वक्किरिगेभ्यो देवानागुंसदयेभ्यो नमो विक्षीणगेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धतस्पदे दरिद्रण्डीललोहिता येषां पुरुषाणाम् येषां पशूनां मा भेर्मा रोमो येषां किञ्चनाममत याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवते इमागुं रुद्राय तपसे कपर्धिने क्षयत्वीराय प्रभरामहे मतिं यथानश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेवदे इच्छञ्जयोश्च मनुराय जय पितादितश्यामदवरुद्रहसनेतो मानो महान्दमुदमानो अर्भकं मान उक्षन्त मुतमान उक्षितं मानो वदीः पितरं मोतमादरं प्रियामानस्तनुगो रुद्ररीलिजः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिजः वीरान् मानो रुद्रभावितो वदीर्हविष्मन्तो नमसा विधेमदे आरान्ते गोघ्नमुदपूरुषग्ने क्षयद्वीराय सुं नमस्मै तेऽस्तु रक्षाजनो अधिजदेव ब्रूह्यता जनः शर्म यच्छ विपरः
स्तुहीसुतं गर्तसुतं युवानं मृगन्न भीममहद्मुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्व्रणक्सुपरित्वेषस्य दुर्मतिरघायोः अवस्थिरामागवद्भ्यस्तनिष्वमीढुवस्तोकायतनयाय मृडया मीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयधन्निधाय कृत्तिं वसान आचरपिनाकं बिभ्रतागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोनिमस्मिन्निव पन्दुताः सहस्राणि सहस्रदा बाहुवो स्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधि भूम्यां तेषां सहस्रयोजनेव धन्वानि तन्मसि नमो रुद्रेभ्यो एन्दरिक्षे दिव्येषामन्नं वायुर्विषमस्तेभ्यो दश प्राचीरदश दक्षिणा दश प्रतीचीरदशोद्दीचीरदशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं विष्मोर्यश्चनोर्द्वेश्चितं वो जम्भे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एष ते रुद्रभागस्त्वं इहश्वतेनावसेन परो मुजवतोति एव ततधन्वा पिनाकहस्तः कृत्तिवासाः ॐ शान्ति शान्ति शान्तिः ॐ अग्नाविष्णोसजोषसे मा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीदिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे पाणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जराच म आत्मा च मे तनुश्च मे शर्मज मे वर्मज मे घानि च मे स्थानि च मे परुगुंसि च मे शरीराणि च मे ज्येष्ठञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरिष्मा च मे द्राघूया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगश्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जलिष्यमानं च मे सूक्तं च मे सुकृतं च मे तं च मे वेद्यं च मे भूतं च मे भविष्यश्च मे सुपतं च म वृद्धं च म वृद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे पंच मे मयश्च मे प्रियंच मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रंच मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणंच मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वंच मे महश्च मे संविच्च मे ज्ञात्रंच मे सूश्च मे प्रसूश्च मे तीरंच मे च मे मृतंच मे क्ष्मंच मे नामयच्च मे जीवातुश्च मे दीर्घायुर्मंच मे नमित्रंच मे भयंच मे सुगंच मे शयनंच मे सूषा च मे सुधिनंच मे ऊर्च मे सून्द्रता च मे पयश्च मे रसश्च मे घृतंच मे मधुच मे सग्दिश्च मे सपीदिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रंच मे और्विद्यंच मे रयिश्च मे रायश्च मे पुष्टंच मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णंच मे पूर्णतरंच मे क्षितिश्च मे कूयवाश्च मे अन्नंच मे क्षुश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे बुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियंगवश्च मे नभश्च मे श्यामागाश्च मे नीवाराश्च मे श्माज मे मृत्तिकाज मे गिरयश्च मे पर्वताश्च मे शिखदश्च मे वनस्पतयश्च मे हिरण्यंच मे द्वीपंच मे त्रपुश्च मे श्यामंच मे लोहंच मे अग्निश्च मे
आपश्चमवीरुधयश्च मे ओषधयश्च मे गृष्टपच्चञ्च मे कृष्टपच्चञ्च मे ग्राम्याश्च मे पशव आरण्याश्च मे यज्ञेन कल्पन्ताम् वित्तञ्च मे विद्युश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्मच मे शक्तिश्च मे रथश्च मे एवश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पति च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे श्विनो च मे इन्द्रश्च मे मरुदश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्ष मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे भूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे अधिपतिश्च मे उपागुंसुश्च मे ऐन्द्रियामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मंथी च मे आग्रयणश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पार्थिवतश्च मे हार्योजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे धृष्णियाश्च मे सृजश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे धृजवने च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभश्च मादवनीयश्च मे आग्नेर्दञ्च मे हविर्दानञ्च मे ग्रहाश्च मे सदश्च मे पुरोडाशाश्च मे पजदश्च मे बभ्रदश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे रगश्च मे सूर्यश्च मे प्राणश्च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे शक्तिरङ्गुलयोदिश्च मे यज्ञेन कल्पन्तां रक्ष मे साम च मे स्तोम च मे यजुश्च मे दीक्षा च मे तपश्च मे व्रतञ्च मे होरात्रयोर्वृष्ट्या बृहद्रतन्दरे च मे यज्ञेन कल्पेतां गर्भाश्च मे वत्साश्च मे त्रयवी च मे दित्यवाच्च मे दित्योही च मे पंचावी च मे पंचाविश्च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्योही च मे पष्टवाच्च मे पष्टौही च मे उक्षा च मे वशा च मे वृषभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे चतुस्रश्च मे अष्टौ च मे षोडश च मे विंशतिश्च मे द्वात्रिंशश्च मे षट्त्रिंशश्च मे चत्वारिंशश्च मे चतुश्चत्वारिंशश्च मे षष्ठाचत्वारिंशश्च मे षष्ठाचत्वारिंशश्च मे वाजश्च प्रसवश्च यजुश्च क्रतुश्च सुवश्च मूर्धा च वृष्णियश्चान्त्यायन शान्त्यश्च भुवश्चाधिपतिश्च क्रीडादेवहूर्मनुर्यज्ञैर्बृहस्पतिरुक्ता मदानि सपुंसुजद्विश्वे देवा सूक्तवाचः पृथिवी मातरमामाहि गुंजीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदीन् देवेभ्यो वाचमुद्यासगोदुसृषेण्याः मनुष्येभ्यस्तम्मा देवा बन्धुशोभायै पितरो मदन्तु ॐ शान्ति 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 तूर्चपट्टि स्वामी
ओम सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपाद भूमिं विश्वतो वृत्तिर्यत्प्रत्यशाङ्कुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं उदामृतत्वस्येषा यथन्नेनातिरोहति एतावानस्य महिमातो ज्यायाविष्टपुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यावृतं दिवि त्रिपादूर्ध्व उदयेत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत शासनानशने अभि तस्माद् विराड जायता विराजोऽधिपुरुषः स जातोऽत्यरिच्यत पश्चाद् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्म शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवायत् यज्ञन्तन्वाना भद्नं पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा आयजन्त साध्यार्षयश्च ये तस्मादिज्ञासामानिजत्निरे छन्दागुंसिजत्निरे तस्मादजस्तस्मादजायत तस्मादश्वाजायन्त एकेशो भयाजतः गावो हजत्निरे तस्मात् जाता अजावयः यत्पुरुषं वेदादुः गतिधाव्यकल्पयन् मुखं किमस्य गो बाहुका ऊरुपादावुच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुजतस्य यद्वैश्यः वद्भ्यागुं शूद्रो वजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो वजायत मुखाद् इन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीद् अन्तरिक्षं शीर्ष्णोद्यौ समावर्तत तथा लोकागुम् आकल्पयन्न वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदन् यथास्ते धाता पुरस्ताद्यमुदा जहार चक्रः प्रविद्वान् प्रतिजश्च तस्रः त्वमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते अतो देवा आवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामाभिः इदं विष्णुर्विचक्रमे त्रेधा निददे पदं समूढमश्यपागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन् विष्णो कर्माणि पश्यत यतो व्रतानि पाश्वशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुरादतं तद्विप्रासोऽभिपन्यवो जाघ्रवान् सस्समिन्दते विष्णोर्यत्परमं पदम् ॐ महान् दन्त्वा महिनां साम्राज्यं दर्शनीनां देवी जनत्रियजि जनत भद्रा जनत्रियजि जनत देवश्चत्वादविदुः प्रसवे श्विनोरुबाहुभ्यां भूष्णोर्हस्ताभ्यां अग्नेस्तेजसा सूर्यश्च वर्चस्येन्द्रियेणाभिषिञ्चामि बलाय श्रिययसे नाद्याय भूर्भुवस्सु वरों पट्कोण्डि अमृताभिषेको अस्तु रत्नाभिषेको अस्तु जलाभिषेको अस्तु पुष्पाभिषेको अस्तु शान्तिः पुष्टिस्तुष्टिश्चास्तु अभिषेकस्नानं स्नापयामि ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवं
अक्षरं परमं पदं विश्वतः परमा नित्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मैश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तस्मन्नारायणः परः यच्चकिञ्चिज्जगत्सर्वं दृश्यते श्रूयते पिवा तूर्चपट्ट अन्तर्बहिश्च तत्सर्वं स्वामी अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्यकविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मघोषः प्रतीकाक्षगुं हृदयं चाभ्यतो मुखम् अधोनिष्ट्यावितशान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् संततगुं शिलाविस्तुलं पट्टपट्टं तस्यान्ते विचिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्जिर्विश्वतो मुखः सोऽग्रभुग्विभजन्तिष्ठन्नाहारभजरः कविः वीर्यगूर्ध्वमदश्यायैरश्मयस्तस्य सन्तता सन्तापयति सन्देहमापादतलमस्तकः नीलतो यदमध्यस्ताद्विद्युल्लेखे भवास्वराढ नीवारशूकवत्तन्वी पीताभास्वस्त्यनूपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्चेन्द्र सोऽक्षरः परमस्वराढ ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गृहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः स्पन्दनापो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्सुवरों नारायणाय विद्महे वासुदेवाय धीमहि यस्ते मन्यो विदधवज्रसायकतः ओजः पुष्यति विश्वमानुषक सहाय्यामदा समारयन्त्वया आयुजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवासदेवो मन्युर्होता वरुणो जातवेदाः मन्युं विषाईरदे मानुषीया पाहिनो मन्यो तपासा सजोषाः अभीः मन्यो तपासस्तवीयान् तपासा युजा विजहि शत्रून् अमित्रः व्रत्रः दस्युः च विश्वावसून्या भरात्वन्नः त्वं हि मन्यो अभिभूत्योजा स्वयं भूर्भावो अभिमातिशाः विश्वजर्षनिस्साहुरिस्सः वानस्मास्वोज प्रतनासुधेहि अभागस्सन्नपपरेतो अस्मितव कृत्वा मन्यो अक्रदुर्जिहीडाहं स्वातनूर्बलदेयाय मेहि अयन्ते अस्म्युपमे हिर्वां प्रदिजिनः साहुरे विश्वधायः मन्यो वज्रिन्नभिमामावृत्स्वहनावधश्यून् ऋतभोऽध्यापेः अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्घनावभूरि जुहोमि दे धरुणं मध्वो अग्रमुभा उपां शुप्रतमापि भावा त्वया मन्योदरथमारुजन्तो हर्षमानासो धृषिता मरुत्वः तिग्मेशव आयुधाः संसिषानाभिप्रयन् तु नरो अग्निरूपाः अग्निरिव मन्योत्विषितः सहस्वसेनानीर्णः साहुरे हूतयेदि हत्वा यशत्रून् विभाजस्व वेद ओजो मिमानो विम्रधो नुधस्मान् सहस्वमन्यो अभिमातिमस्मै रुजन् वृणन् प्रामृणन्
व्रेहि शत्रून् उग्रन्ते पायो नन्वारु रुद्रे वशी वशन्नयस एकजत्वम् एको बहुनामसि मन्यवीळितो विषं विषं युध एसंसिषाधि अकृतरुत्वया आयुजा वयं द्युमन्तं घोषं विजयाय कृण्महे विजयेशकृदिन्द्र इवानवभ्र ओस्माकं मन्योऽधिपा भवेह प्रियन्ते नामस्सहुरे घृणीमसि विद्मातमुत्संयता आबभूता भूत्या सहजा वज्रसायकसहो बिभर्ष विभूत उत्तरं कृत्वा नो मन्यो सह वेदि महाधनस्य पुरुहूत संसृष्टमुभयं समाकृतमस्मभ्यं संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्योभियन्दधाना हृदयेषु शत्रवः पराजितासुवापनीलयन्तां धन्वनागा धन्वनाजिञ्जयेम धन्वना तीव्रसमदो जयेम धनुष्शत्रोरवः कामं कृणोतु धन्वना ॐ श्रीमहाशास्त्रे नमः महादेवाय नमः महादेवसुताय नमः व्ययाय नमः लोककर्त्रे नमः लोकभर्त्रे नमः लोकभर्त्रे नमः परात्पराय नमः त्रिलोकरक्षकाय नमः धन्विने नमः तपस्विने नमः भूतसैनिकाय नमः मन्त्रवेदिने नमः महावेदिने नमः मारुताय नमः जगदीश्वराय नमः लोकाध्यक्षाय नमः अग्रण्ये नमः श्रीमतये नमः प्रमेयपराक्रमाय नमः सिंहारूढाय नमः गजारूढाय नमः हयारूढाय नमः महेश्वराय नमः महायोगिने नमः महामायिने नमः महाज्ञान्ने नमः महास्थिराय नमः देवशास्त्रे नमः भूतशास्त्रे नमः भीमसहासपराक्रमाय नमः नागहाराय नमः नागकेशाय नमः योमकेशाय नमः सनातनाय नमः सुगुणाय नमः निर्गुणाय नमः निराश्रयाय नमः लोकाश्रयाय नमः गणाधीशाय नमः चतुष्षष्टि कलामयाय नमः ऋग्यजुस्साम अथर्वणरूपिणे नमः मल्लकासुरभञ्जनाय नमः त्रिमूर्तये नमः ज्ञान्ने नमः महाज्ञान्ने नमः कामदाय नमः कमलेक्षणाय नमः कल्पवृक्षाय नमः विद्यावृक्षाय नमः विभूतिदाय नमः संसारतापविच्छेत्रे नमः पशुलोकभयङ्कराय नमः रोगहन्त्रे नमः प्राणधात्रे नमः परगर्वविभञ्जनाय नमः नीतिमते नमः पापभञ्जनाय नमः पुष्कलापूर्णसंयुक्ताय नमः परमात्मने नमः सदाङ्ग्यादित्यसङ्काशाय नमः बलिने नमः भक्तानुकम्बिने नमः देवेशाय नमः भगवते नमः मंगलमहनीराजनदीपं दर्शयामि पंचाशद्भयमङ्गलं जगदाभो पंचास्त्रोमङ्गलं शिरोलङ्कारसन्मङ्गलं शङ्कराय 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 मङ्गलं हरिमनोहराय मङ्गलं हराय मङ्गलं राजराममङ्गलं कृष्णमङ्गलं हरीशमङ्गलं मनोहराय शाश्वताय मङ्गलं मङ्गलमहनीराजनदीपं दर्शयामि मङ्गलमहनीराजनदीपान्तरं शुद्धाचमन्यं समर्पयामि मन्त्रपुष्पाञ्जलिं समर्पयामि भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नः शास्त्रः प्रचोदयात् इति मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि प्रदक्षिणते यानि कानि च पापानि जन्मान्तर्कृतानि च यानि कानि च पापानि जन्मान्तर्कृतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भव त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष शबरीश्वर प्रार्थनापूर्वक नमस्कारान् समर्पयामि नमस्करोमि साष्टाङ्ग नमस्कारं जयेति
अक्षन्तानि यस्य स्मृत्या जनामोक्त्या तपः पूजा क्रियादशु न्यूनं सम्पूर्णतां याति शुद्ध्यो वन्दे तमच्युतम् अनण्डिमन्त्रहीनं क्रियाहीनं भक्तिहीनं शबरीश्वर यत्पूजितं मया देव परिपूर्णं ततस्तु मे अनेन श्री पूर्ण पुष्कलाम्बा समेत हरिहरपुत्र अय्यप्प स्वामी देवता अर्पणमस्तु सर्वे लोकाः समस्ताः सुखिनो भवन्तु।